ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमः सोमाय च रुद्राय च। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमस्ताम्राय च अरुणाय च। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमः शङ्गाय च पशुपतये च। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमो उग्राय च भीमाय च। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमो अग्रेवधाय च दूरेवधाय च। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमो हन्त्रे च नियसे च। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकर्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं नमो वृक्षेभ्यो हरिकेशेभ्यः। श्रीं सौद्दुं ॐ नमो भगवते हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे च स्वाहा।